हरि ओम नमः सभाभ्यः सभापतिभ्यश्च इदानीं भवतां समीसां छात्राणां ज्योतिषानुरागिणां पाठकाणां च ज्योतिषगणितस्य ई स्नातकोत्तर पाठ्यक्रमेस्मिन् सुस्वागतं वर्तते। अयभो मित्राणि भवन्तः यथा जानन्ति यत् पञ्चमं इदं पत्रं वर्तते। पत्रेस्मिन् सूर्यसिद्धान्तस्य पूर्वार्धभागः सुनिश्चितः वर्तते। तत्र अद्यतनीयः पाठः वर्तते सवर्तते एकोनविंशः पाठः, तस्य नाम ज्ञाचापयोः सम्बन्धज्ञानम्, अर्थात् ज्ञाचापयोः सम्बन्धं कथं भवति, ज्ञापदेन किम् अवगम्यते, चापपदेन किम् अवगम्यते, एवं च ज्ञा आनयनं कथं शास्त्रेषु अङ्गीकृतं वर्तते, चापयो तावत् चापस्य प्रयोजनं, चापस्य निष्पादनं, चापस्य निर्माणं च केन विधिना कथं वा कर्तुं शक्यते, एतादृशाः बहवः विचारणीयाः विषयाः पाठेऽस्मिन् समाहिताः सन्ति। अयि भो मित्राणि, प्रत्येकस्यापि पाठस्य कानिचित् उद्देश्यानि भवन्ति। उद्देश्यम् अधिकृत्य यदि अस्माभिः विचार्यते यत् किं किम् उद्देश्यं वर्तते, तर्हि प्राथम्येन निरूप्यते यत् छात्राः ज्ञाचापयोः सम्बन्धज्ञाने सर्वप्रतिपादने च दक्षाः भविष्यन्ति। कस्यापि अभीष्टचापस्य ज्ञासाधने प्रवीणाः भविष्यन्ति, यतोहि चापस्माध्यव्यत् चापात्मकं मानम् आगच्छति, ततो ज्ञासाध तत्र ज्ञापरिणामनं क्रियते। अतः चापतः ज्ञासाधनं चापे न वा ज्ञापरिणामनं कथं कर्तुं शक्यते, तस्मिन् कर्मेणि तावत् प्रवीणाः भविष्यन्ति। एवमेव ज्ञासाधनस्य तावत् प्रयोजनज्ञाने चतुराः भविष्यन्ति। एवं च इष्टज्ञातः चापानयनस्य प्रक्रियां परिज्ञाने अपि कुशलाः भविष्यन्ति। तथा च ज्योतिर्गणिते ज्ञाचापयोः महत्त्वमपि तावत् प्रतिपादयितुं दक्षाः प्रवीणाः वा भविष्यन्ति छात्राः। अयि भो मित्राणि, यदि पाठस्यास्य परिचयः अस्माभिः निरूप्यते यत् पाठस्य मूलत्वं किमिति, तर्हि वस्तुतः भूमण्डलोपरि निवसतां मानवजीवजन्तुवनस्पत्यादि सकलचराचराणाम् उपरि खगोलीयविशिष्टपिण्डानां ग्रहसंज्ञकानां प्रभावः भवत्येव। अस्माकं ज्योतिषशास्त्री स्वान्तर्निहितगत्याधारेण एव इति सम्पिण्डानाम् अन्यपिण्डेतराणां तावत् ग्रहसंज्ञा कृता। एतेषु ग्रहेषु रविचन्द्रयोः प्रभावस्तु प्रत्यक्षरूपेण सर्वत्रैव दृश्यते, अनुभूयते च। अन्येषां पञ्चताराग्रहाणां स्वरूपगतिस्थितिप्रभवादीनाम् अध्ययनं अस्माकम् प्राचीनाचार्यैः कृतं, तथा च सिद्धान्तसंहिताहोराग्रन्थेषु वैज्ञानिकरूपेण तावत् संरचनामाध्यमेन किमपि विशिष्टं निबद्धम् इति। अस्माकम् उपरि ग्रहाणां प्रभावनिर्धारणात् प्राक् एतेषां खगोलीयस्फुटस्थितिः ज्ञानं साधनं च आवश्यकं मत्वा तैः स्पष्टग्रहसाधनाय विधिद्वयं तावत् विकसितं प्रदर्शितं वा। प्रथमस्तु तावत् किं भवति, वेदविधिः। कथमिति, वेदेन ग्रहाणां कीदृशी स्थितिः भवति, अस्माभिः नग्नचक्षुषा वा विभिन्नवेदयन्त्राणां माध्यमेन तावत् ग्रहाणां स्पष्टमानं संसाध्यते। अपरविधौ तावत् किं भवति, गणितप्रक्रियया विभिन्नसंस्काराणां साहाय्येन ग्रहाणां स्पष्टीकरणं कर्तुं शक्यते। वस्तुतः अनयोः द्वयोरपि परस्परसाहाय्येनैव ज्योतिषशास्त्रं विकसितं जातम् एवम् अनुमीयते। यतोहि केनापि एकेनापि विधिना सर्वत्र ग्रहस्पष्टीकरणं न भवितुं शक्यते, न कर्तुं वा शक्यते। वातावरणक्षेत्रखगोलीयपरिस्थितिकारणवशात् सर्वदा वेदकार्यं न सम्भाव्यते, अतः गणितस्य आवश्यकता अस्माभिः पदे पदे अनुभूयते। एवमेव गणितविधिना तावत् ग्रहाणां स्पष्टीकरणम् अत्र क्रियते, इदमेव अभीष्टमपि वर्तते। परन्तु शनैः शनैः तस्मिन् कर्मण्यपि स्थूलता समायाति, यतोहि खगोलीयपिण्डाः सर्वदैव नियतगतिकाः न भवन्ति, कालान्तरे तेषां
विभिन्न मान्यसु परिवर्तनम् आयाति, अतः तत्परिवर्तनस्य सामंजस्य संस्थापनार्थं बीज संस्कारादिकं वेदेन विना न भवितुं शक्यते। एवं प्रकारेण ग्रह स्पष्टीकरणे उभयोरपि पक्षयोः महत्त्वं दरीदृश्यते। वस्तु स्थिति किं भवति मित्राणि, गणित माध्यमेन ग्रह स्पष्टीकरण अवसरे ज्या इत्यस्य उपाधीयता महती वर्तते। इदं तु वयं सर्वेपि जानीमः यद् अस्माकं शास्त्री ग्रहाणां व्रताकारः भ्रमणमार्गस्य कृतः, अतः व्रताकारेऽस्मिन् मार्गे तेषां स्थितिज्ञानार्थं ज्या ज्ञानं च अनिवार्यम् अस्ति। अस्याः ज्यायाः सिञ्जनी मौर्वी गुण तावत् गुणेत्यादयः पर्यायवाचिनः शब्दः प्राप्यन्ते। अस्याः महत्त्वम् अङ्गीकृत्यैव सिद्धान्तपरम्परायां सर्वेऽपि आचार्यैः सर्वैरपि आचार्यैः स्वस्वकृतग्रन्थेषु ज्यायाः स्वरूपं निरूपितं, तथा च केन प्रकारेण चापात् ज्यासाधनं ज्यातः चापसाधनं कर्तव्यम् इति सर्वमपि विवेचितमस्ति। वस्तुस्थिति किं भवति, ज्या चापयो संबंध प्रसंगे सर्वप्रथमं तु अनयोः सामान्य रूपेण परिचयः आवश्यकः वर्तते। यदि सामान्य रूपेण तु कस्यापि व्रतस्य अभीष्टखण्डस्य एक प्रान्ताद् अपर प्रान्तं यावत् सरलाखरा ज्या रेखा भवति सैव ज्यापदवाच्य भवति। विषयेऽस्मिन् आचार्य भास्करस्य वचनमस्ति यत् चापे तु दत्तो भयतो दिगङ्कात् ज्ञेयं तदग्रबद्धरज्जोरर्थं ज्यकार्धम्। अनेन किं ज्ञायते यद् अस्याः तावत् चापाग्रद्वयबद्धरज्जुरूपायः अर्धं ज्याकारर्थं भवति। अपि च कमलाकराचार्यमतानुसारेण अतोत्र पूर्वचिह्नाच्च भुजां सानेकतस्ततः यावद् जावत्रद्रकं त्रियग रेखा प्राक्सूत्रको ज्यका, अर्थात् चापस्य एक प्रान्तात् तदितर प्रान्तगत व्यासरेखोपरि लम्बः तस्य चापस्य ज्या भवति। इदानीं वर्तमान समये आधुनिकानां मते ज्यायाः यत्स्वरूपं वर्तते तदुपस्थाप्यते कोणोत्पादन रेखयोरेव, तावत् किं भवति इष्टस्थाने तावत् बिन्दुं कृत्वा तस्माद् परस्यां कृता लम्बात् कोणिष्ठबिन्दुद्वयन्तरेण आद्य लब्धं तत्कोणस्य ज्या स्यात्। अस्याः नवीनज्यायाः स्वरूपावलोकनेन ज्ञायते यत् इमं तु कोणीयज्या वर्तते, तथा च प्राचीनभिन्नताज्या चापज्या वर्तते। तथापि अस्याः कोणीयज्यायाः या परिभाषा वर्तते तस्याः मूले तु प्राचीनाचार्याणां परिभाषा अस्ति। वस्तुतः भारतीयपारम्परिकगणिते तु सर्वत्र चापस्य एव प्राधान्यं भवति, परन्तु आधुनिकगणिते कोणस्य प्राधान्यं दृश्यते। यथोदाहरणरूपेण वयं सर्वेऽपि द्रष्टुं शक्नुमः यत् भारतीयसिद्धान्तज्योतिषे अभीष्टचापयोः योगस्यान्तरस्य च ज्याकोटिसाधनं यथा प्राप्यते तथैव आधुनिकगणिते अभीष्टकोणयोः योगस्यान्तरं च ज्यादि तावत् साधनं क्रियते। इदानीं क्षेत्रमाध्यमेन एतत् सर्वं प्रदर्श्यते, पश्यन्तु तावत् कथमिति कोणात्मकं मानेन एतस्य व्यवहारः कृतः वर्तते, क इति केन्द्रं वर्तते कस्यापि वृत्तस्य, कर अर्थात् कलतुल्यं वृत्तव्यासार्धं निर्मितं वर्तते, य र ल व यद्वर्तते तत् चापखण्डः वर्तते, र ल इत्यनेन कोण र क ल इत्यस्य चापम् अस्ति, तथा च र च एवमेव ख ग अर्थात् कलरेखोपरि लम्बौ स्तः। तत्र र च र ल चापस्य ज्या प्राचीनमतानुसारेण वर्तते, एवं च अत्र क र च अर्थात् क ख ग त्रिभुजयोः साजात्यादिगनुपातः क्रियते चेत् किं भवति, अर्थात् ख ग ख क ख यदि क ग
कखेन यदि खग विभज्यते तदा तस्य मानम आयाति, अथवा क र इत्यनेन यदि र च विभज्यते तदा एतस्य मानम आयाति। अर्वाचीन मतेन त्रिज्या रूपमिता यदि गृह्यते चेत् एतस्य स्वरूपं भवतां समक्षं प्रस्तूयते, पश्यन्तु तावत् वस्तुति स्थिति भवति। आधुनिक गणिते आंगल भाषायां इयं ज्या साइन इति नामना प्रयुज्यते, तथा च अस्याः साधनस्य सूत्रमपि उपर्युक्त स्वरूप सदृशम् एव वर्तते। यथा इदानीं परिचयस्य आदौ अस्माभिः पठितं यत् प्राचीनाचार्यैः चापस्य एक प्रान्तात् तदन्य प्रान्तगत व्यासरेखोपरि कृतस्य लम्बस्य ज्या संज्ञा कृता। किमर्थं तैः अस्याः ज्या संज्ञा कृता इति यदि विचार्यन्ते तर्हि इदं प्रतिभाति यत् चापं तु धन्वाकारं भवति, तथा तस्य उभय प्रान्तबद्धा रेखा इव पूर्णज्या शब्देन व्यवह्रियते। सिद्धान्तज्योतिषे पूर्णज्यायाः प्रयोगः न भवति, यतः तस्याः अर्धखण्डस्य नाम अर्धज्या एव तावत् संज्ञा जीवा वा ज्या इति कृता। यथोक्तम् अपि अस्माकं भास्कराचार्य प्रमुखैः सिद्धान्तशिरोमणौ यत् अर्धज्यैव ज्याभिधानात्र वेद्या। एवं प्रकारेण भुजचापस्य ज्या भुजज्यां, कोटिचापस्य ज्या कोटिज्या इत्यादयः तावत् भवन्ति। वस्तुतः पारम्परिकगणितस्वरूपे तु त्रिज्यामानं तावत् यथा त्रि चतुः त्रि अष्ट कलामितं सर्वत्र पठितमस्ति, परन्तु अर्वाचीनगणनापद्धतौ त्रिज्यामानं रूपमितं स्वीकृतं वर्तते। तथापि गणितीयोपपत्तौ मान प्राप्तौ च अंतरम नायाति, किंतु सिद्धान्तस्तु उभयत्र समैव। इदानीं प्रसंगानुरोधेन आधुनिक गणित पद्धत्या अनुसारेण कोणात्मक मानेन ज्या कोटिज्यादीनां विभिन्न मान प्रदर्शिका सारणी यत्र मया उपस्थाप्यते, पश्यन्तु तावत् कथं स्वरूपम् आधुनिक गणिते आधुनिक सिद्धान्तपद्धतौ वा स्वीकृतं वर्तते। यथा यदि कोणस्य मानं शून्यपरिमितं भवति तर्हि ज्या शून्यमपि, कोज्या एकतुरूपतुल्यमेव भवति, स्वशून्यतुल्यं, कोस्पशून्यमेव, छेदं तावत् एकपरिमितं, कोटिछेदं शून्यं परिमितं। यदि त्रिंशत् कोणस्य ज्या संसाध्यते तदा किं भवति, अर्धतुल्यमेव, कोज्या तावत् स्वयमेव दृश्यते। एवमेव अन्येषां प्रदर्शनं भवतां समक्षं क्रियते यत् तावत् पञ्चचत्वारिंशत् परिमितं यदि मानं कोणात्मकं भवति तस्य ज्या कोज्या छेदनादि कथं भवति, षष्टिपरिमितं यदि गृह्यते तदा तस्य मानं कीदृशं वर्तते। एवमेव यदि नवति स्वीक्रियते तदा ज्यामानं कथं भवति, कोज्यामानं किं भवति, छेदन किं भवति, कोच्छेदनादीनां। तावत् ये प्रमुख षट् सम्बन्धाः सन्ति कोणस्य तदानुधारेण तदनुसारेणैव अत्र सर्वमपि समाहितं वर्तते, कृतं च वर्तते। अयो मित्राणि यदि अस्माभिः विचार्यते पाठेऽस्मिन् चेत् किं भवति, ज्येन प्रकारेण पारम्परिकरीत्या यादृशी परम्परा ज्या ज्ञानस्य प्रसिद्धा वर्तते तथा आधुनिकज्ञानस्य नास्ति। भवतु नाम यद्यपि अनयोर्मध्ये किमपि अन्तरं नास्ति, रूपतुल्यं त्रिज्यां मत्वा तदेव मानम् अत्रापि कर्तुं शक्यते, परञ्च तावत् कलात्मकमानस्वीकरणे सति येन प्रकारेण सारल्येन अस्माभिः एकविंशत्यंशानां ऊनविंशत्यंशानां द्वादशंशानां त्रयोदशंशानां वा ज्या संसाधनम् अनया ज्योतिषशास्त्रोक्तरीत्या कर्तुं शक्यते तथा आधुनिकप्रवृत्त्या न भवति, तत्र कालो अधिकः तावत् व्ययीक्रियते। एवमेव बहु तावत् महत् कष्टम् अनुभूय महत् परिश्रमम् अनुभूयैव तस्य मानं सारल्येन अस्माभिः कर्तुं शक्यते, यद्यपि प्राचीनपरम्परायां सारल्येन एतस्य ज्ञानं कर्तुं शक्यते। अयो मित्राणि बहूनि पारिभाषिकपदानि यत्र सन्ति येषाम् अत्र सङ्ग्रहोऽपि विद्यते, भवद्भिः एतस्य अध्ययनम् अवश्यमेव करणीयम्। अग्रे यदि विचार्यते अस्माभिः वृत्तचित्रं चरैः किं भवति, द्वयमिव मुख्यत्वेन प्रतिपादितम्।
ज्ञातः चापानेनम चापतः ज्ञानेनम यथा उदाहरण रूपेण मया गृहीते चेत किं भवति। यदि दस अंशानां ज्ञा संसाधनं क्रियते यत् परिमात्मकं भवति ततः ज्ञातः चापस्यानेनं कथं कर्तुं शक्यते इदमपि वर्णितं वर्तते। पश्यन्तु तावत् कीदृशं मनोरमं वर्णनं तत्त्वात् अस्माकं सूर्यसिद्धान्तग्रन्थे प्रतिपादितं वर्तते यद् लिप्तास्तत्तजमैर्भक्ता लब्धं ज्ञापिण्डकं गतं गत गम्यांतराभ्यस्तम विभजित तत्वलोचनैः तद अवाप्त फलम युज्यम ज्यापिंडे गत संज्ञके स्यात् क्रमज्या विधिरयम् उत्क्रमज्यास्वपि स्मृतः। एतादृशी प्रक्रिया तावत् प्रतिपादिता वर्तते जस्य अन्वयः भवति लिप्तः तत्त्वजमयी भक्ता लब्धं गतं ज्यापिण्डकं गत गम्यांतराभ्यस्तम तत्वलोचनैः विभजित तद अवाप्त फलम गतसंज्ञके ज्यापिण्डे युज्यम अयम क्रमज्ञा विधि स्यात् उत्क्रमज्ञास्तु स्वयमेव स्मृतः विपरीत रीत्या यथा गत दिने मया प्रोक्तमपि प्रतिपादितं च अस्ति। इदानीं यदि एतस्य व्याख्यानं दृश्यते चेत् पश्यन्तु कीदृशम् अस्य व्याख्यानं वर्तते। लिप्तः अर्थात् अभीष्ट भुजस्य भुजचापस्य तावत् ज्ञा संसाधनं कर्तुं वयम् उद्यतः स्मः तत्र किं भवति तस्य कोटिचापस्य कलाः अर्थात् पञ्चविंशत्युत्तरशतद्वयेन तावत् किं भवति तत्तजमैः अर्थात् पञ्चविंशत्युत्तरशतद्वयेन भक्ता लब्धं यद्वर्तं तत्तु गतं ज्यापिण्डं भवति यदवशिष्टं तत्तु गत गम्यन्तराभ्यस्तम् अर्थात् गत ऐस ज्यापिण्डयो अन्तरेण सङ्गुणितं तत्तलोचनैः विभजेत् अर्थात् द्विशतोत्तर पंचविंशति विभजेत यद अवाप्तं तद फलं गत पिंडे योज्यं तदा स्पष्टमानं अस्माकं भवेत्। अयि भो मित्राणि यदि अस्माभिः सरलार्थः दृश्यते तर्हि किं भवति ज्ञा साधन प्रसंगे यावदंशात्मकस्य चापस्य ज्ञा साधनम् अभीष्टं वर्तते तावदंशानां परिणमनं सर्वप्रथमं कलासु कर्तव्यं। प्राप्त कलः पञ्चविंशत्युत्तरशतद्वयेन विभाजितः तदा लब्धसङ्ख्यातुल्यगतज्ञापिण्डानि भवन्ति। एवमत्र यदि अस्माभिः एतस्य उत्पत्तिज्ञानं कर्तुं शक्यते तर्हि विचार्यते यत् एकस्मिन् वृत्ते षड्नवतिज्ञः तावत् तदनुसारेण वृत्तस्य एकस्मिन् पादे चतुर्विंशतिज्ञा पठिताः सन्ति तत्र एकैकं ज्ञापिण्डं शतद्वयोत्तरपञ्चविंशतिकलाभिः ज्ञा साधनार्थं चाप साध्य चापस्य कला एभिर् शतद्वयोत्तर पञ्चविंशति कलाभिः भाजितः तदा लब्धमानं तु गतज्ञापिण्डं भवति। शेषमानेन त्रैराशिकानुपातः क्रियते यत् यदि शतद्वयोत्तर पञ्चविंशति कलाभिः गतगम्यज्ञयोः अन्तर्तुल्याज्ञा वृद्धिः भवति तर्हि आभिशेष कलाभिः का इति। एवं भवतां समक्षं दृश्यते यत् पश्यन्तु तावत् कीदृशी तावत् स्थिति भवति अनुपातिक व्यवस्था च प्रतिपादिता वर्तते। अस्यां शेषाभिप्रायिकज्यावृद्धौ गतज्यापिण्डे योजितायाम् इष्टज्या प्राप्ति इति सुस्पष्टम् एव अस्ति। यथा उपर्युक्तत्रैराशिकानुपातेन क्रमज्ञा साधनं क्रियते तथैव उत्क्रमज्ञा साधनम् अपि भवति द्वयोरेव उत्पत्ति समाना एव अस्ति। यदि विशिष्टं मतम् अत्र प्रदर्शितं वर्तते यस्य दृश्यते चेत् किं भवति वस्तुतः ज्ञा साधनावसरे यदनुपातः क्रियते तत्र वस्तुतः पञ्चविंशत्युत्तरशतद्वयकलामितः गतैश्चयोः अन्तरं लभते तर्हि शेषकलाभिः किमिति इत्यनुपातः सदैव समीचीनः भविष्यति। यदा एकस्याः कलायाः या ज्ञा तद्विगुणितं मानं कलाद्वयस्य मानं तथा च त्रिगुणितं मानं कलात्रयस्यापि भवेत्। परन्तु अत्र व्रतस्य षडनवत्यंशमितस्य तत्त्वासीमितचापस्य ज्ञाचापयोः अभिदत्वात् कलस्य तत्र तत्त्वस्य कलापरिमितं चापं सरलरेखाकारं तथा च तदनुरूपमेव शेषचापम् अपि स्वीकृत्य सरलक्षेत्रयोः साजात्यं मुररीकृत्य शेषसम्बन्धितं ज्ञाखण्डं साधितमस्ति। वस्तुतः
यदि आदौ उत्क्रमज्ञायाः ज्ञानं भवेत् तदा ततः पूर्णज्ञा ज्ञानं कृत्वा सरल रूपेण एव इष्टज्योत्क्रमज्ञायाः इष्टज्ञाक्ष ज्ञानं भवितुं शक्यते यथा गणित माध्यमेन सूत्र रूपेण वा अत्र प्रदर्शयते पश्यन्तु भवन्तः गणितीय स्वरूपं किमिदं भवति प्रथमज्ञा वर्गात् यदि प्रथमोत्क्रमज्ञा वर्गं योज्यते तथा प्रथम पूर्णज्ञा वर्गं भवति परञ्च प्रथमोत्क्रमज्ञा वर्गम किं भवति तत्त्रिज्या विशोध्य प्रथम कोज्या अन्यैव वर्गम विशोध्य यदि संसाध्यते चेत् प्रथमोत्क्रमज्ञा भवति एवमेव गणितीय प्रक्रिया भवतां समक्षं दृश्यते कथं कथं केन प्रकारेण च ज्ञा क्रमोत्क्रमज्ञा इष्टोत्क्रमज्ञादीनां साधनम् अत्र प्रतिपादितं वर्तते एवं प्रकारेण प्रथमपूर्णज्ञा वर्गेण यदि प्रथमोत्क्रमज्ञा समुपलभ्यते तदा इष्टपूर्णज्ञा वर्गेण किम् इत्यनुपातेन इष्टोत्क्रमज्ञा तथा च इष्टपूर्णज्येष्ठोत्क्रमज्ञयोः वर्गान्तरस्य मूलम् इष्टज्ञा भवति परन्तु प्रथमम् इष्टोत्क्रमज्ञायाः अज्ञानाभावात् तावत् इष्टपूर्णज्ञाया अपि ज्ञानं न जायते अतः अत्यन्तविस्तृतप्रक्रियां त्यक्त्वा ग्रन्थेऽस्मिन् सुखार्थं लघ्वीप्रक्रिया अङ्गीकृता वर्तते अनेन मानं किञ्चित् स्थूलं प्राप्यते अतः अस्माभिः अवश्यमेव विचारणीयः अयि भो मित्राणि यदि एतस्य उदाहरणं स्वीकृत्य अस्माभिः विचार्यते यत् येन सारल्यं भवति गणितादिक्रियासु अतः उदाहरणरूपेण मया उपस्थाप्यते भवतां समक्षं च यत्र चापात्मकं मानं त्रिंशत्यंशपरिमितं भवति तस्य यदि ज्ञासाधनं क्रियते चेत् किं भवति तस्य कलात्मके परिणामने सति त्रिंशत् अंशं यदा षष्टिभिः सङ्गुण्यते तदा अष्टौशत् कलापरिमितं भवति अष्टौशत् कला यदा पञ्चविंशत्युत्तरशतद्वयेन विभज्यते चेत् किं भवति शेषं शून्यं भवति एवमेव अष्टौ तावत् आगच्छति भागफलं तत्र अष्टमं ज्यापिण्डम् एक सप्त एक नव परिमितं कलात्मकं भवति यतोहि अत्र शून्यं शेषं वर्तते यतः गतज्यापिण्डस्य मानम् एव तच्चापस्य ज्यामानं भवति अतः त्रिंशदंशानां ज्या एक सप्त एक नव कलात्मकं भवति इति स्पष्टम् इदानीं द्वितीयम् उदाहरणं स्वीकृत्य उच्यते चेत् किं भवति अष्टपञ्चाशत् परिमितं यदि अंशात्मकं मानं तर्हि तस्य कलात्मकं करणे किं भवति त्रि चतुः अष्ट शून्यं तत् कलात्मकं मानं भवति पञ्चविंशत्युत्तरशतद्वयेन भाजिते सति पञ्चदश तत् गत्या गतपिण्डं भवति शेषं तावत् पञ्चोत्तरशतमेकं भवति एवं शेषं यद् पञ्चोत्तरशतं तुल्यं भवति एवं च तद्यः गतज्ञापिण्डं पञ्चदश एषज्ञा तावत् षोडश षोडश पञ्चदश ज्ञापिण्डयोः मध्ये यदन्तरम् एक एक नव तुल्यं भवति ततः अनेन क्रियते सूत्रानुसारेण यत् द्वि द्वि पञ्च परिमिते यदि एक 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 शून्य पञ्च एक शून्य पञ्च प्राप्यते तदा एक एक नव परिमिते किमिति स्वल्पान्तरत्वात् षट् पञ्चाशत् लभते अनयोः मानं यदि पञ्चदश ज्यापिण्डे युज्यते चेत् किं भवति पश्यन्तु द्वि नव एक पञ्च परिमितम् अष्टपञ्चाशत् अंशानां ज्या भवति एवमेव अन्यदपि उदाहरणं अनेन प्रकारेण बहूनि उदाहरणानि अस्माभिः कर्तुं शक्यते अयि भो मित्राणि यदि इदानीम् अन्यद्रीत्या यदि प्रस्तूयते चेत् किं भवति धनु संसाधने केन अर्थात् चापस्य संसाधनं कथं कर्तुं शक्यते यथा आचार्येण प्रतिपादितं यत् ज्यां प्रोज्य शेषं तत्त्वासिहतं तद्विवरोद्धृतं संख्या तत्त्वासि संवर्गे संयोज्य धनुरुच्यते एवं ज्यां प्रोज्य शेषं तत्त्वासिहतं तद्विवरोद्धृतं संख्या तत्त्वासि संवर्गे संयोज्य धनु उच्यते अस्य सरला व्याख्या भी वर्तते यथा भवतां समक्षं दृश्यते यत् यस्याः ज्यायाः चाप साधनं कर्तव्यं तस्याः इष्टज्ञातः पूर्वपठिता
योग्या जीवा शुद्ध्यति ताम प्रोज्य विशुद्ध वा शीशम जदवशिष्टम सतद्वये उत्तर पंचदशभि संगूढ्य गत खंडाग्रिम खंडयोः अंतरेण फलम भक्तम तदा एतस्य मनम समायाति। पश्यन्तु तावत् कीदृशम् एतस्य स्वरूपम सरलार्थ रूपेण वर्तते यत् यदि कस्यापि इष्टज्यायाः संसात्मकं चापमानं साधनीयं तर्हि सर्वप्रथमं तु ग्रन्थोक्त चतुर्विंशति ज्यापिण्डेषु बृहत्तमं ज्यापिण्डं यस्य विशोधनम् अभीष्टज्यातः भवितुं शक्यते तं इष्टज्यातः विशोधयेत्। तदनन्तरं यदवशिष्यते तत् पञ्चविंशतिशतद्वयेन सङ्गुण्य गतगम्यज्ययोः अन्तरेण विभजेत् तदा यल्लभ्यते सा लब्धिस्तु विशोधित ज्यापिण्ड संख्यायाः शत द्वयोत्तर पञ्चविंशतिश्च गुणनफले योजनीया तदा लब्धिः अभीष्ट ज्यापिण्डस्य कलात्मकं चापमानं भवति। यदि एतस्य उपपत्ति ज्ञानम् अस्माभिः क्रियते चेत् किं भवति पश्यन्तु इष्टज्यातः चापानयनस्य उपपत्तिस्तु इष्टचापतः ज्याचापस्य अनयने तावत् यादृशी प्रक्रिया वर्तते ततो विपरीता अत्र दृश्यते। विशद्रूपेण वस्तुतः येन प्रकार यत्र धनं कृतं तत्र तु ऋणं कर्तव्यं यत्र तु भाजनं कृतं तत्र तु गुणनं कर्तव्यं यत्र गुणनं कृतं तत्र तु भाजनं कर्तव्यम् एवं विपरीतरीत्या विपरीतसंस्कारेण तावत् यथा ज्यातः चापस्य आनयनं सारल्येन अस्माभिः कर्तुं शक्यते। अतः यावन्तः जीवाः शुध्यन्ति सा गतसंज्ञा गतज्या संख्या भवति। यावत् यच्चावशिष्टः भवति तेन अनुपातः क्रियते यद्यदि गतगम्यज्ययोः अन्तरेण तत्त्वासिनः कला लभ्यन्ते तदा अवशिष्टज्यामानेन का शेषसम्बन्धिनः कला आगच्छति। तस्य पञ्चविंशत्युत्तरशतद्वयकलावृद्ध्या एकैकचापखण्डानां ज्या पठिता अतः शुद्धसङ्ख्या तत्त्वलोचनगुणिता तथा चानुपातलब्धशेषज्या चापकलाभिः सहिता अभीष्टज्यायाः चापकला भवेयुः इति उत्पन्नम्। अयो मित्राणि यदि उदाहरणं स्वीकृत्य किमपि विचार्यते चेत् पश्यन्तु यत्र इष्टज्या त्रिषड्द्वयपरिमितं वर्तते तस्य चापं किम् इति तत्र विशुध्यते विंशतिज्या त्रिद्वयम् एकं यदि त्रिषड्द्वयोर्मध्ये विशोध्यते चेत् शेषम् एकचत्वारिंशत् तुल्यम् अवशिष्टं भवति। गम्यज्या एकविंशतिज्या त्रिसप्तद्वयपरिमितं गतगम्यान्तरम् एकपञ्चाशत् परिमितं भवति। अतः सूत्रानुसारेण विचार्यते यदि एकपञ्चाशत् परिमितैः तावत् द्विपञ्चपरिमितं प्राप्यते तदा एकचत्वारिंशद्भिः किमिति अनुपातः अशीत्यधिक एकशतम् आयाति। अतः गतज्या या संख्या विंशति अतः विंशति यदा तावत् द्विपञ्चभिः सङ्गुण्यते तदा पञ्चचत्वारिंशत् कलापरिमितं भवति। एवं पञ्चचत्वारिंशत् यत् कलात्मकं मानं तत् अशीत्यधिक एकशतं युज्यते चेत् अभीष्टज्यायाः च कलात्मकं मानं किं भवति चतुःषड् अष्ट शून्यं। यदि तावत् षष्ठभिः संविभज्य अंशात्मकं मानम् अस्माभिः निरूप्यते चेत् तस्य मानम् अष्टसप्ततिपरिमितम् अर्थात् इदं यस्य ज्यामानं भवति तस्य चापमानम् अष्टसप्तति भवति अष्टसप्तति अंशात्मकौ मान अंशात्मकम् इदं मानं सिद्ध्यति। अनेनैव प्रकारेण इष्टज्या यत् द्वि नव एक पञ्च परिमिता गृहीता तत्र तावत् अंशात्मकं चापात्मकं मानम् किम् इति भवितुं शक्नोति। तर्हि पश्यन्तु तया इव रीत्या अर्थात् षोडशज्याजा वर्तते पञ्चदशज्याजा वर्तते अनयोः अन्तरम् अनुपातेन गतगम्ययोः अन्तर्वशाच्च इदं मानं संजायते तदा अनुपातः किं भवति यदि एक एक नव परिमिते द्वि पञ्च प्राप्यते तदा षट् पञ्चाशत् मध्ये किमिति एक तत्र पञ्चाधिकं शतम् एकशतम् इति आयाति। पुनश्च पञ्चदशी ज्या भवति तथा द्विपञ्चपरिमितैः सङ्गुण्य यदि अस्माभिः विचार्यते तस्य मानं किं भवति पश्यन्तु अग्रे एतस्य कलात्मकं मानम् आगच्छति त्रिचतुः अष्ट शून्यमेव
एवं तो यदि षष्ठिभिर् विभज्यते चेत् किं भवति तावत् अष्टपञ्चाशत् अंशाः समागच्छन्ति। अनेनैव प्रकारेण तावत् अन्यासां ज्ञानं संसाधनवशात् तावत् अस्माभिः एतस्य संसाधनं वा कर्तुं शक्यते। अयि भो मित्राणि यदि अस्माभिः विचार्यते चेत् अनेन प्रकारेण ज्ञातः चापतः वा सर्वेषां मानानां संसाधनं सारल्येन अस्माभिः भवितुं शक्यते। अयि भो मित्राणि यदि पाठस्यास सारांशिका विचार्यते मूलम् अस्माभिः अन्विष्यते यत् किं किं चात्र प्रतिपादितमस्ति तर्हि किं भवति। वस्तुतः गणितमाध्यमेन ग्रहस्पष्टीकरणार्थं ज्ञा चापयोः ज्ञानं परमावश्यकं भवति। वृत्ताकार मार्गे भ्रमणमाणानां ग्रहाणां स्थितिज्ञानार्थं ज्ञा आवश्यकता भवति। परन्तु द्वैगता रेखा जीवा चापस्य कथ्यते इति ज्ञायाः सामान्या परिभाषा वर्तते। प्राचीनगणिते ज्ञा चापयोः प्रयोगो भवति स्म। अर्वाचीनगणिते तु कोणज्ञायाः प्राधान्यं सर्वत्र दृश्यते। आधुनिकगणिते इयं ज्ञा साइन इति पदेन परिलक्ष्यते। सिद्धांत ज्योतिषे पूर्णज्ञायाः उपयोगो न वर्तते अतः अर्धज्ञा एव ज्ञापदेन सर्वत्रैव सिद्धान्तकारैः कृता स्वीकृता च वर्तते। इदानीं पूर्वपाठेषु चतुर्विंशतिज्ञापिण्डानि उत्क्रमज्ञापिण्डानि च पठितानि तेषाम् एव साहाय्येन पाठेऽस्मिन् विस्तृतरूपेण तावत् बहुविध्यानुसारेण अभीष्टज्ञातः चापानयनं तथा च अभीष्टचापात् ज्ञानयनं च कर्तुं शक्यते। निष्पद्यते निर्गलितार्थो यद्भवति तत् वस्तुतः ज्ञानयनस्य चापानयनस्य या प्रक्रिया आचार्येण सूर्यसिद्धान्ते दत्ता वर्तते सा सर्वातिशायी प्रमुखत्वेन तावत् निर्दिष्टमस्ति। यतः अस्माभिः एतस्य उपयोगः सर्वत्रैव करणीयः। अत्रैव मया विरम्यते। जयतु भारतं, जयतु संस्कृतम्।